श्री गणेशाय नमः, श्री सरस्वत्यै नमः, श्री वेदपुरुषाय नमः, गुं गुरुभ्यो नमः। हरिः ओम पावकानः सरस्वती बाजे बिर्बाजिने वाते जगण्यं वष्टुधिया वसु चोदयत्रे सूर्यतानाञ्च तन्ते सुमतीनां जगण्यां दधे सरस्वती महो अर्णः सरस्वती प्रचेतयति केतुना धियो विश्वाभिराजति जत जाग्रतः दूरम् उदयतेत्युत ऐति दैवम् तत ॐ इत्योम् सुप्तस्य तथा एव एति दूरङ्गममिति दूरम् गमम् ज्योतिवम् ज्योतिः एकम् तत मे मनः शिव सङ्कल्पमिति शिव सङ्कल्पम् अस्तु येन कर्माणि अपसः मनीखिणः जगने कृण्वन्ति विदथेखु धीराः जट अपूर्वम् दक्षम् अन्तरित्यन्तः प्रजानामिति प्रजानाम् तत मे मनः शिव सङ्कल्पमिति शिव सङ्कल्पम् अस्तु जत प्रज्ञानमिति प्रज्ञानम् उत चेतः द्वितीः च जत ज्योतिः अन्तः अमृतम् प्रजामिति प्रजासु तस्मात् न ऋते किम् च न कर्म क्रियते तत मे मनः शिव सङ्कल्पमिति शिव सङ्कल्पम् अस्तु येन इदम् भूतम् भुवनम् भविष्यत परिग्रहीतमिति परिग्रहीतम् अमृतेन सर्वम् येन जगन्यः तायते सप्त होतेति सप्त होत तत मे मनः शिव सङ्कल्पमिति शिव सङ्कल्पम् अस्तु हरिः ओम्।